इदानीं ई स्नातकोत्तर पाठशालायां भवतां स्वागतम् अत्र विधीयते। अयि बहुमित्राणि भवन्तः जानन्ति एव यदिदं पत्रं वर्तते सिद्धान्तशिरोमणि नामकं तृतीयं पत्रं। पत्रेऽस्मिन् बहवः विषयाः पठनीयाः सन्ति, बहवश्च पाठाः सन्ति। इदानीं भवतां समक्षं तावत् अक्षक्षेत्रम् अधिकृत्य तावत् व्याख्यानं मया उपस्थाप्यते। इदानीम् अक्षक्षेत्रस्य कीदृशं वैशिष्ट्यं वर्तते? अक्षक्षेत्र नाम्ना पदेन किं व्यवह्रियते शास्त्रेऽस्मिन्? अस्माकं भास्कराचार्येण किं किं च प्रतिबोधितम् अस्ति, किं किं च प्रतिपादितं वर्तते? इदम् अक्षक्षेत्रम् अधिकृत्य तावत् भवतां समक्षं समेषामपि स्फुटीकरणं मया क्रियते। प्रत्येकस्यापि पाठस्य किमपि उद्देश्यं भवति। उद्देश्य ज्ञानं विना कदापि अस्माभिः एतस्य ज्ञानं न कर्तुं शक्यते। यः कः पाठः पठनीयः वर्तते, कस्य अध्ययनं तावत् अस्माभिः कर्तव्यं, किं च क्रियते। अतः सर्वप्राथम्येन मया उद्देश्यम् अधिकृत्य किमपि निरूप्यते। पश्यन्तु, अक्षक्षेत्रस्य ज्ञानात् गोले निपुणताम् आगमिष्यति। एवं अक्षक्षेत्रस्य ज्ञाने नैपुण्यं धार्यते अस्माभिः। कथमिति? किम् अक्षक्षेत्रं भवति? अक्षक्षेत्रस्य महत्त्वपूर्णम् अस्माकं शास्त्रे अतीव महत्त्वपूर्णं मत्वा आचार्यैः बहुधा बहुषु स्थलेषु एतस्य चर्चा कृता वर्तते। एवं खगोलीय भौगोलीय नियामकानां ज्ञानं सारल्येन न कर्तुं शक्यते। कीदृशं भौगोलीयं स्वरूपं वर्तते, कथं च खगोलिकस्वरूपं वर्तते, ज्योतिषशास्त्रे तस्य ज्ञानम् अक्षक्षेत्रवशादेव अस्माभिः कर्तुं शक्यते। सूर्यादीनां ग्रहाणां साधनं छायया अपि कर्तुं शक्यते। अन्यत् यदुद्देश्यं वर्तते, दिग्देशकालादीनां मापने अपि कुशलो भविष्यति। अर्थात् यः अक्षक्षेत्रम् अवलम्ब्य सर्वमपि सविस्तरं ज्ञानं करिष्यति तावत् तैः दिग्देशकालादीनां ज्ञानं स्वयमेव कर्तुं सारल्येन वा कर्तुं शक्यते। पश्यन्तु तावत् वस्तुतः शास्त्रेऽस्मिन् वर्णितं वर्तते यत् अक्षांशवशात् उत्पन्नानि क्षेत्राणि अक्षक्षेत्राणि इति। अर्थात् साक्ष्ये देशे एव एतादृशानि क्षेत्राणि उत्पद्यन्ते। एवं निरक्ष्यस्य उत्पत्तिः न भवितुम् अर्हति। तर्हि विचार्यते किं नाम अक्षांशः? अर्थात् अक्षांशवशात् उत्पन्नानि यत् क्षेत्राणि तत्र अक्षांशस्य महत्त्वपूर्णं स्थानं वर्तते। इदानीं यदि अक्षांशस्य गणना अस्माभिः क्रियते तदा अस्माकं भास्कराचार्येण वासनाभाष्ये स्वयमेव उक्तं यत् निरक्षदेशात् यथा यथा उत्तरतो गच्छति तथा तथा उदग्ध्रुवम् उन्नतं पश्यति, तथा यैर्भागैः ध्रुवः उन्नतः तैरेव भागैः अक्षसंज्ञको भवति। एतादृशी परिभाषा तावत् न केनापि आचार्येण मन्ये तावत् दत्ता। यथा अस्माकं भास्कराचार्येण सारल्येन एतस्य ज्ञानं, प्रायोगिकं ज्ञानं, लौकिकं ज्ञानं च प्रदर्शितम् इति अस्माभिः स्वयमेव अनुभूयते। यथा यथा अस्माभिः उत्तरदिशि गम्यते तावत् तथा तथा ध्रुवस्य उन्नतिः प्राप्यते। ध्रुवोन्नतिः अक्षांशः, यस्य प्रयोगः अस्माकं ज्योतिषशास्त्रेऽपि कृतं वर्तते, क्रियते च। एवमेव खस्वस्तिक निरक्ष खस्वस्थिकयोः वा स्वसमस्थान ध्रुवस्थानयोः यदन्तरं स एव अक्षांशः। अर्थात् अक्षांशो नाम ध्रुवोन्नतिः। अनेन स्पष्टतरं प्रतीयते तावत्। एवं खस्वस्तिकात् निरक्ष खस्वस्तिकया यदन्तरं जाम्युत्तरवृत्ते वर्तते तदन्तरम् एव अक्षांशः। एवं तत्र पश्यन्तु किं भवति? दक्षिणतो विश्वन्मण्डलं न तं पश्यति। विश्वन्मण्डलस्य तिर्यक्स्थितत्वात् तदा श्रुतानि होरात्रवृत्तानि स्वस्थाने तिरश्चीनानि भवन्ति। अतः साक्ष्ये देशे खगोलवलयानां तिरश्चीनत्वात् भगोलवलयानां च सम्पातात् तिरस्त्राणि क्षेत्राणि उत्पद्यन्ते, तानि एव वस्तुतः अक्षक्षेत्राणि इति उच्यन्ते। इदं त्रिभुज आकार गृहीतमिदं अक्षक्षेत्रं
शास्त्रेषु अंगीकृतं वर्तते। तत्र किं भवति? तत्र स्वरूप विषयम् अधिकृत यदि अस्माभिः उच्यते चेत् किं भवति? समकोणात् कर्णोपरि लंबनोत्पादन द्वारा त्रिभुज क्षेत्रांतर्गतस्य त्रिभुज द्वयस्य साजात्यात् अक्षक्षेत्राणि अनेकानि भवितुम् अर्हन्ति, किन्तु अस्माकं गोले मुख्यतया 8 अक्षक्षेत्राणि गृहीतानि सन्ति। एवं नास्ति यत् 8 एव अक्षक्षेत्राणि वर्तन्ते। एतादृशानि बहूनि क्षेत्राणि अस्माकं शास्त्रे प्रतिपादितानि सन्ति, येषां ज्ञानम् अस्माभिः क्रियते, करणीयं च वर्तते। शास्त्रेऽस्मिन् वस्तुतः अक्षक्षेत्रम् अधिकृत्य यादृग्विचारम् अस्माकं शास्त्रे प्रतिपादितं वर्तते, तत्र बहूनि पारिभाषिकपदानि सन्ति, बहूनि च वर्तन्ते। इदानीं यदि एतस्य समग्ररूपेण एकस्मिन् वृत्तचित्रे स्वरूपम् अस्माभिः दृश्यते चेत् ईदृशं स्वरूपं भवति यथा भवतं समक्षं दृश्यते। पश्यन्तु, 8 अक्षक्षेत्राणि यत्र निर्दिष्टानि सन्ति, कीदृशं स्वरूपं भवति, प्रत्येकस्मिन् क्षेत्रे किं किं च, कः तावत् लम्बज्या भवति, एवं च कुत्र पलभा वर्तते, कुत्र तकुज्या वर्तते, एवं तत्र भुजकोटिकर्णाभ्याम् अथवा आधारलम्बकर्णाभ्यां केन प्रकारेण इदं क्षेत्रं विभाजितं वर्तते अस्माकं गोले। 8 एव अक्षक्षेत्राणि संजातानि वर्णितानि च विद्यन्ते, तेषां स्वरूपं भवतां समक्षं स्वयमेव दृश्यते। पश्यन्तु तावत् कीदृशानि सन्ति, कथं च एतस्य निर्माणम् अस्माकम् आचार्यैः ग्रहगणनायां कृतमिति एतत् सर्वमपि स्वयमेव भवतां समक्षं दृश्यते। पश्यन्तु तावत् मूलश्लोकः कीदृशः वर्तते। तत्र आचार्येण उच्यते, भुजोक्षभाकोटीर्णाङ्गुलोना कर्णोक्षकर्णः खलु मूलमेतत् क्षेत्राणि जान्यक्षभवनानि तेषां विद्येवमानार्थयशः सुखानां लम्बज्जकाकोट्यथाक्षजीवा भुजोत्र कर्ण त्रिभुजे त्रिभज्या कुज्या भुजः कोट्यपक्रमज्या कर्णोग्रका च त्रिभुजं तथेदं तथैव कोटिः समवृत्तशङ्कु अग्राभुजस्तद्धृतिरत्र कर्णः भुजोपमज्या समना च कर्णः कुज्योनिता तद्धृतिरत्र कोटिः अग्रादिखण्डं कथिता च कोटि उद्वृत्तिना दोः समणोपमज्या उद्वृत्तिना कोट्यथाग्रकाग्र खण्डं भुजस्तत्श्रवणः त्रिज्या खण्डं यदुर्ध्वं समवृत्तशङ्कुर्यत्तद्धृतस्तावथ कोटिकर्णौ अग्रादिखण्डं भुज एवमष्टौ क्षेत्राण्यमुन्यक्षभवानि तावत् यत् स्वरूपम् अस्माकं शास्त्रे प्रतिपादितं वर्तते अक्षक्षेत्रम् अवलम्ब्य पश्यन्तु एतस्य स्वरूपं कीदृशं भवति। अस्माकं शास्त्रे यद् एतस्य स्वरूपं प्रतिपादितं वर्तते तत्र कीदृशं भवति, कीदृशं परिगणितं च वर्तते। पश्यन्तु तावत् अक्षभानां पलभा सा प्रसिद्धा भुजः भवति, एवमेव द्वादशाङ्गुलशङ्कुः कोटि यत्र भवति, एवम् अनयोः वशात् अक्षकर्णश्च कर्णः भवति। इदं तावत् प्रथमं क्षेत्रं भवति, इदं मूलं भवति। इदम् अक्षक्षेत्रस्य ज्ञाने मूलरूपेण अस्माकं शास्त्रे प्रतिपादितं वर्तते। तत्र दक्षिणोत्तरमण्डले विश्वसम्पाताद् अधोजावान् लम्बः क्षितिजसमसूत्रपर्यन्तः सतत्र कोटिः लम्बनिपातनात् कुमध्ययोरन्तरं साक्षज्या तत्र भुजः भवति। एवमेव अस्माकं शास्त्रे स्वरूपम् एवं च भूम्यां लम्बनाग्रागामी सूत्रं त्रिज्या च तत्र कर्णः इदमपि एकं क्षेत्रम् अस्माकं शास्त्रे प्रतिपादितं वर्तते। पश्यन्तु तत्र किं भवति, अक्षज्या भुजः लम्बज्या कोटि त्रिज्या तत्र कर्णरूपेण अस्माकं शास्त्रे प्रतिपादितं वर्तते। इदं यदि विचार्यते चेत् इष्ट अहोरात्रं यत्र क्षितिजे लगति तस्य प्राक् स्वस्तिकस्य चान्तरम् अग्रा चापांसः तेषां ज्या अग्रा तावती च प्रत्यक्ष क्षितिजे। एवमेव
अग्राग्रयोर्निबद्धं सूत्रम् उदयास्तसूत्रम् अस्माकं शास्त्रे प्रतिपादितं वर्तते। अहोरात्रवृत्ते उन्मण्डल सम्पातस्य प्राच्य परसूत्रस्य च तदनन्तरं सा क्रान्तिज्या सतत्र कोटिः रूपेण प्रतिपादितं वर्तते। एवं यत्र तत्र अग्राकर्णः एवं तदग्रयोरन्तरं सा कुज्या सतत्र भुजरूपेण प्रतिपादितं वर्तते। पश्यन्तु चित्रेऽस्मिन् कुज्या भुजः भवति, क्रान्तिज्या कोटिः भवति, अग्रा च कर्णरूपेण अस्माकं शास्त्रे प्रतिपादितं वर्तते। एवमेव अहोरात्रवृत्त सममण्डल सम्पाताद् अधो अवलम्बः समवृत्त शङ्कुः सा कोटि भवति, अग्रा भुजः वर्तते। एवमेव अहोरात्रवृत्ते ज्याखण्डकं तद्धृति कर्णरूपेण प्रतिपादितं वर्तते। पश्यन्तु अत्र कीदृशं स्वरूपं भवतां समक्षं दृश्यते तावत् अग्रा भुजः भवति, समशङ्कुः तत्र कोटिरूपेण प्रतिपादितं वर्तते, तद्धृति च कर्णरूपेण अस्माकं शास्त्रे गृहीतमिति वर्तते। अनेन प्रकारेण यदि अन्यत् स्वरूपम् अस्माभिः दृश्यते चेत् किं भवति? अग्रे पश्यन्तु, तावत् या कुज्या भवति तत्र कुज्योनिता दद्धृति अहोरात्रवृत्ते ज्यार्धं सकोटिः भवति, उन्मण्डले क्रान्तिज्या सभुजः समवृत्तशङ्कुः कर्णरूपेण प्रतिपादितं वर्तते। यथा क्षेत्रेऽस्मिन् पश्यन्तु, क्रान्तिज्या भुजः भवति, तद्धृत्योन्कुज्या कोटिः, समशङ्कुः च कर्णरूपेण प्रतिपादितं वर्तते। तथा अहोरात्र उन्मण्डलयोः सम्पाताद् अवलम्ब उन्मण्डलशङ्कुः सतत्र भुजः भवति। एवमेव उन्मण्डलवृत्ते क्रान्तिज्या कर्णः, उन्मण्डलशङ्कुमूलम् अस्य प्राच्य परसूत्रस्य च तदनन्तरं तदग्रादिखण्डं सतत्र कोटिः। इदमपि एकम् अक्षक्षेत्रं वर्तते। अस्य स्वरूपम् एवं भवतां समक्षं दृश्यते। उन्मण्डलशङ्कुः भुजः भवति, एवं च अग्रादिखण्डं शङ्कुः, एवं च कर्णस्य स्वरूपमपि भवतां समक्षं प्रतिपादितं वर्तते। यदि तथा एव अन्यत् यत् क्षेत्रं वर्तते स उन्मण्डल शङ्कुकोटिः शङ्कुमूलोदयास्ताद्, तत्र शङ्कुमूलोदयास्तसूत्रयोः अन्तरम् अग्राखण्डं तत्र भुजः भवति। एवमेव कोटिभुजाग्रयोः तदनन्तरं सा कुज्या स तत्र कर्णरूपेण प्रतिपादितं वर्तते। इदम् एकम् अपि अक्षक्षेत्रम् अस्माकं शास्त्रे प्रतिपादितं वर्तते, यस्य स्वरूपं भवतां समक्षं स्वयमेव विद्यते। एवमेव उन्मण्डल शङ्कुना हीनः समशङ्कुः तत्र शङ्कुः ऊर्ध्वखण्डं सकोटिः वर्तते, कुज्योन तद्धृति ऊर्ध्वखण्डं सतत्र कर्णः, एवं च अग्रादिखण्डं भुजरूपेण प्रतिपादितं वर्तते। यथा पश्यन्तु आलेखेऽस्मिन् कीदृशं स्वरूपम् अस्माकं शास्त्रे प्रतिपादितं वर्तते। यदि एतेषां सर्वेषामपि अक्षक्षेत्राणाम् उपपत्तिज्ञानम् अस्माभिः कर्तुं शक्यते, उपपत्तौ कथं वैशिष्ट्यं धार्यते, कथं च एतस्य स्वरूपं प्रतिपादितं वर्तते, कथं च एतस्य गणना अस्माकं शास्त्रे कृता वर्तते, तर्हि निष्पद्यते यत् अक्षभाभुजः ना शङ्कुः द्वादशाङ्गुलः कोटिः, एवं च तत्कृत्योर्योगपदम् इति परिभाषया कर्णस्य आनीनं क्रियते, तर्हि भुज कोटि कर्णवशात् त्रिभुजस्य ज्ञानवशात् च अक्षक्षेत्रस्य ज्ञानम् अस्माभिः सारल्येन कर्तुं शक्यते। एतदुक्तं वर्तते यत् इदं क्षेत्रं वस्तुतः जात्यस्त्रियस्रं वर्तते, ननु अस्य विश्वदिनार्धीय छाया क्षेत्रत्वाद् अक्षक्षेत्रत्वं कथम् इति याः। अत्र जानि अक्षांशोत्पन्नानि क्षेत्राणि तेषाम् इदं मूलभूतम् अर्थं तथा च अक्षप्रभा संगुणितापमज्या तद्वद्दशांशो भवति क्षितिज्येति प्रागुक्त्या वक्ष्यमाणरीत्या कुज्या इत्यस्य संसाधनम् अस्माभिः कृतं वर्तते। एवं च यदि एतस्य विद्येव मानार्थजस्खा सुखानं कथम् इति आचार्येण कृतं, तर्हि उच्यते आचार्येण स्वयं, यथा
विद्यया अस्माभिः मानार्थ जस सुखादीनां ज्ञानं क्रियते इतस्य उपलब्धिश्च भवति तथैव अक्षक्षेत्र ज्ञानवशादपि भवति। यदि अक्षक्षेत्रस्य ज्ञानम् अस्माकं पार्श्वे क्रियते अस्माभिः तस्य अध्ययनं सम्यक्तया क्रियते तर्हि येन प्रकारेण विद्यया अस्माभिः सर्वमपि लप्स्यते प्राप्यते च तथैव अक्षक्षेत्रज्ञानवशादपि सर्वं प्रतिपादितं वर्तते। अतोस्मादेव कारणार्थ मानार्थजसः सुखानां विद्येति अर्थात विद्याशास्त्र ज्ञानं कुर्वती इति प्रतिपादितं वर्तते। येषां मूले यदि अस्माभिः एतस्य गणना क्रियते लम्बज्जकाकोट यथाक्ष जीवा तर्हि लम्बांशानां पूर्वज्ञातानां जाज्यासा लम्बज्या कोटिरूपेण प्रतिपादिता वर्तते। एवं च अक्षांशानां जाज्यासा अक्षज्या प्रतिपादिता वर्तते। एवं अत्र अक्षक्षेत्रेऽस्मिन् भुजे स्थानविशेषेण लम्बक इव गम्यमानं त्रिभुजं जात्रेस्त्रं तत्रेत्यर्थः। अर्थात त्रिज्याकरणः अनेन प्रकारेण अष्टौ अक्षक्षेत्राणां विषये आचार्य भास्कराचार्येण मन्ये तावत् सम्यक् विवेचनं कृतं वर्तते। तत्र पश्यन्तु किं भवति, यः भुजः भवति स तु लम्बरूपेण प्रतिपादितं वर्तते, यः कोटिः वर्तते स तु आधाररूपेण। इदानीम् अपि अस्माभिः आधुनिकमानेन साइन कोसाइन इत्याद्येग्नेण्ट् माध्यमेन सर्वम् अपि त्रिभुजे जात्यत्रिभुजे वा सर्वापि गणना प्रतिपादिता वर्तते। तत्रापि यदि ज्यामानम् अस्माभिः क्रियते तर्हि लम्बः यदा कर्णेन विभाज्यते तदा स्वरूपं भवति। यदि कोज्या इत्यस्य ज्ञानं क्रियते तदा यदा कर्णेन आधारः विभज्यते चेत् भवति। यदि स्पर्शज्या इत्यस्य ज्ञानम् अस्माभिः क्रियते चेत् लम्ब यदा विभज्यते लम्बस्य यदा विभाजनं वा अस्माभिः क्रियते तया एव रीत्या तथैव अस्माभिः कर्तुं शक्यते। एवं आधारेण यदि लम्बः विभज्यते चेत् स्पर्शज्या भवति। एवम् अत्र अनुपातेन अस्माभिः ज्ञायते अत्र सर्वेषु त्रिभुजेषु अक्षज्या लम्बज्या स्पर्शज्यायाः मानं स्वजात्ये तुल्यमेव भवति। यदि अस्माभिः तस्य ज्ञानम् अस्माभिः क्रियते चेत् तस्य स्वरूपं बहुषु शास्त्रेषु भिन्न भिन्न रूपेण प्रतिपादितं वर्तते। परञ्च तेषां समेषामपि मानानि सर्वेषामपि यद् मानं विहितं शास्त्रेषु वर्तते तत्तु समान एव। यथा पश्यन्तु तावत् विशेषेण रूपेण आचार्य भास्करेण उच्यते तावत् यत् ज्याक्षांशः यदि अक्षकर्णैः अक्षभुजः विभज्यते चेत् मिलिष्यति। एवमेव यदि अक्षकर्णेन अक्षकोटिः विभज्यते चेत् लम्बज्या भवति। एवमेव अक्षकोटिः यदि अक्षकोट्या यदि अक्षभुजः विभज्यते चेत् अक्षांशस्य स्पर्शज्या आयाति समागच्छति च अस्माकं स्वरूपम्। एवं यदि अक्षक्षेत्र प्रथमे अक्षक्षेत्रे अस्माभिः दृश्यते यत् कीदृशं स्वरूपम् अत्र प्रतिपादितं वर्तते तथापि तथैव निष्पद्यते। तत्र अक्षांशज्या इत्यस्य गणना कृता वर्तते, लम्बज्या अक्षांशस्य स्पर्शज्या इत्यादिना विधिना सर्वमपि अस्माकं शास्त्रे सर्वं सारल्येन तावत् प्रतिपादितं वर्तते। यदि अक्षक्षेत्रस्य वैशिष्ट्यम् अनेन प्रकारेण अस्माभिः दृश्यते चेत् पृथक् पृथक् समेषामपि किमपि सारल्येन च वर्णनम् अस्माकं शास्त्रे अवश्यमेव प्राप्तुं शक्यते। इदानीं भवतां समक्ष द्वितीयं क्षेत्रं वर्तते, तस्य यदि उपस्थापनं क्रियते चेत् किं भवति, तत्र अक्षज्या लम्बज्या एवं अक्षांशस्य स्पर्शज्या इत्यस्यानेन अस्माभिः क्रियते। तद्वशाच्च क्षेत्रमिदं निर्मीयते। एतस्य निर्माणमपि तथैव भवितुम् अर्हति। उपपत्तौ अस्माकम् आचार्येण बहु विस्तरेण तावत् तस्य चर्चा कृता मन्ये तावत्। अब इदानीं यदि अक्षक्षेत्रस्य तृतीयं क्षेत्रं विचार्यते तस्य स्वरूपं कीदृशं भवति, तत्र पश्यन्तु तावत् अक्षज्या किं भवति। एवम् अत्र अग्रया यदा विभज्यते कुज्या एवं अक्षज्या, एवं च अग्रया यदि क्रांतिज्या विभज्यते चेत् लम्बज्या भवति। एवमेव क्रांतिज्या यदि कुज्या विभज्यते चेत् अक्षांशस्य स्पर्शज्या आयाति। अनेन प्रकारेण तावत् तृतीयं क्षेत्रं निष्पद्यते। एवमेव चतुर्थ क्षेत्रं यदि दृश्यते तस्य स्वरूपं कीदृशं भवति तर्हि
तद्धृतिभिः यदि अग्रा विभज्यते चेत् अक्षज्या आयाति एवमेव तद्धृत्या यदि समशंकुः विभज्यते चेत् लम्बज्या इत्यस्यानेन अस्माभिः कर्तुं शक्यते। एवमेव यदि अक्षांशस्य स्पर्शज्या इत्यस्य साधनं समशंकुना अग्रा विभज्यते चेत् भवति। अनेन प्रकारेण चतुर्थ क्षेत्रस्य संसिद्धिः जायते। यदि पंचम अक्ष क्षेत्रम् अवलम्ब्य विचारः क्रियते चेत् किं भवति? यदि समशंकुना क्रांतिज्या विभज्यते चेत् अक्षज्या समायाति। एवमेव क्रांतिज्या तद्धृतिऊनकुज्या यदि विभज्यते चेत् लम्बज्या याति। अनेन प्रकारेण अक्षांशस्य स्पर्शज्या इत्यस्य क्रमे तद्धृतिऊनकुज्यया यदि क्रांतिज्या विभज्यते चेत् तस्य स्वरूपम् आयाति। अनेन प्रकारेण पंचम क्षेत्रं निष्पद्यते। इदानीं यदि षष्ठ क्षेत्रम् अवलम्ब्य विचारः क्रियते कीदृशम् अस्य स्वरूपं भवति तर्हि भवति यदि क्रांतिज्यया उन्मण्डल शंकुः विभज्यते चेत् अक्षज्या भवति। यदि क्रांतिज्यया तत्र उन्मण्डल शंकुर्ध्वखण्डं यदि विभज्यते चेत् लम्बज्या आगच्छति। एवमेव यदि अग्रादिखण्डेन उन्मण्डल शंकुः विभज्यते चेत् अक्षांशस्य स्पर्शज्या आयाति। क्रमेऽस्मिन् षष्ठ अक्षक्षेत्रस्य सम्पूर्तिः भवितुम् अर्हति। एवमेव पश्यन्तु तावत् सप्तम क्षेत्रे कीदृशं वैशिष्ट्यं वर्तते तत् भवति यदि कुज्या तत्र विभज्यते अस्माभिः तर्हि अक्षज्या आयाति। एवमेव कुज्यया यदि उन्मण्डल शंकुः विभज्यते चेत् लम्बज्या आयाति। एवमेव स्पर्शज्ञाने यदि अग्राग्रखण्डं विभज्यते उन्मण्डल शंकुना तदा तस्य स्पर्शज्या आयाति। क्रमेऽस्मिन् सप्तम अक्षक्षेत्रस्य परिपूर्तिः भवितुम् अर्हति भवति च। यदि अन्तिमं यत् क्षेत्रम् अस्माकं शास्त्रे प्रतिपादितं वर्तते अष्टमम् अक्षक्षेत्रं यदि तद्धृति ऊर्ध्वखण्डेन अग्रादिखण्डं विभज्यते चेत् अक्षज्या समायाति। एतस्मिन्नेव उपक्रमे यदि तद्धृति ऊर्ध्वखण्डेन समशंको ऊर्ध्वखण्डं विभज्यते चेत् लम्बज्या आयाति। क्रमेऽस्मिन् यदि समशंकोर्ध्वखण्डेन अग्राग्रखण्डं यदि विभज्यते चेत् अक्षांशस्य स्पर्शज्या आयाति। अनेन क्रमेण अष्टौ अक्षक्षेत्राणां स्थितिः तत्र संजायते। अत्र अक्षज्या लम्बज्या स्पर्शज्यानां मानं सर्वेषु अक्षक्षेत्रेषु तुल्यमेव भवति। तत्र यथा अस्माकं शास्त्रकारेण सविस्तरमत्र प्रतिपादितं वर्तते। पश्यन्तु तावत् यदि पलकर्णः विभज्यते पलकर्णेन विभज्यते पलभा अग्रया विभज्यते कुज्या तद्धृतया विभज्यते अग्र्या समशंकुना विभज्यते क्रांतिज्या एवमेव तत्र शंकुना विभज्यते। इदानीं च बहु प्रकारेण शास्त्रकारेण एतस्य स्वरूपं सारल्येन तत्र प्रतिपादितं वर्तते। एवं च बहुवैशिष्ट्यं तत्र मरीचिकारेण स्वकीयटीकायाम् एवं च स्वयमेव वासनाभाष्याचार्य भास्करेण येन प्रकारेण यच्च येन संबंधितं वैशिष्ट्यं वर्तते तस्य स्फुटीकरणं तत्रैव आचार्येण यथा कृतं वस्तु स तु श्लाघनीयं वर्तते। वस्तुतु आदरणीयम् इदं मतम् अयं प्रयासश्च वर्तते येन अस्माभिः सारल्येन तत्सम्बन्धी विषयाणां ज्ञानं सारल्येन अस्माभिः कर्तुं शक्यते। अनेन प्रकारेण बहूनि वैशिष्ट्यानि एतादृशानि सन्ति अक्षक्षेत्रम् अवलम्ब्य। यतोहि त्रिप्रश्नाधिकारादालभ्य बहुषु स्थानेषु बहुषु स्थलविशेषेषु च एतस्य ज्ञानं प्रतिपादितं वर्तते अस्माकं शास्त्रे। अक्षक्षेत्रज्ञानं विना बहुषु स्थलेषु काठिन्यम् अनुभूयते। यदि च अक्षक्षेत्रस्य साजात्यसम्बन्धस्य विविध अक्षांशबोधक स्थानविशेषाणां लम्बांश विश्लेषक स्थानानां च निर्धारणम् अस्माभिः क्रियते तस्य ज्ञानं च क्रियते तदा सारल्येन तत्सम्बन्धी समेषां विषयाणां स्फुटीकरणे अक्षक्षेत्रस्य महत्त्वं स्वयमेव अस्माभिः दृश्यते। इदानीम् अक्षक्षेत्रस्य भुजकर्णयोः अनुपातः यः वर्तते स तु लम्बज्या माध्यमेन किरणप्रकारेण वर्तते। एवं च अक्षक्षेत्रस्य कोटिकर्णयोः अनुपातः कीदृशानि सन्ति तावत् अक्षांशज्या स्पर्शज्या
इत्यादीनां समेषामपि विषयाणां बोधः तत्र सारल्ये न कर्तुं शक्यते। पश्यन्तु तावत् अग्रे कीदृशं स्वरूपम् अस्माकं शास्त्रे वर्तते। न केवलं कोटिकर्णयोः एव अनुपातः वर्णितः वर्तते, अपि तु वक्षक्षेत्रेऽस्मिन् भुजकोट्योरनुपाताः अपि वर्णिताः सन्ति। तत्तत् कीदृशं वैशिष्ट्यं वर्तते, कथं च एतस्य अनुपातः अस्माभिः करणीयः इत्यादि एतादृशानां समेषामपि विषयाणां तत्र बहुविस्तरं वर्णनम् अस्माकं शास्त्रे प्रतिपादितं वर्तते आचार्यभास्करेण। येन प्रकारेण अक्षक्षेत्रस्य चर्चा अस्माकं भास्कराचार्येण कृता, मन्ये तावत् न अन्यैः आचार्यैः तथाविधा कृता। न केवलम् अक्षक्षेत्रस्य चर्चा एव आचार्येण अत्र क्रियते, अपि च बहुषु स्थलेषु एवं च बहूनां तत्र विश्लेषणशक्तीनां बलं समाहृत्य तावत् बहुवैशिष्ट्यम् अधिकृत्य वारं तदेव विषयम् अस्माकं समक्षं स्फुटयति आचार्यः। यदि यावत् अस्माभिः अवगमने न कापि बाधा भवेत्, यावत् निसंशयं ज्ञानम् अस्माकं समक्षं न भवेत्, तावत् कृत्वा आचार्येण वारं भ्रशं तावत् अक्षेत्रम् अवलम्ब्य चर्चा कृता, वर्णनं च सम्पादितम् अत्र वर्तते ग्रन्थेऽस्मिन्। सारांशरूपेण यदि एतस्य ज्ञानम् अस्माभिः क्रियते, सारांशिकारूपेण च एतस्य अध्ययनम् अस्माभिः क्रियते चेत् किं भवति? वस्तुतः तस्तु गोलीयक्षेत्रप्रपञ्चज्ञानार्थम् अक्षक्षेत्राणां ज्ञानं तु परम आवश्यकं भवति। कीदृशं वैशिष्ट्यं वर्तते, गोलीयक्षेत्रवैशिष्ट्यं च कथम् अस्माकं शास्त्रे गृहीतमिति एतस्य ज्ञानं यदि कर्तुं शक्यते तर्हि अक्षक्षेत्रस्य ज्ञानं महत्त्वपूर्णं तत्र वर्तते, शास्त्रेषु प्रतिपादितं वर्तते एतादृशम्। एवं च पाठेऽस्मिन् एतानि अक्षक्षेत्राणि तु अक्षांशवशादुत्पन्नानि भवन्ति, अर्थात् साक्षी देशे एव एते सम्भवन्ति, न च निरक्षे। एतस्य ज्ञानम् अनेन पाठेन तावदस्माभिः कर्तुं शक्यते। एवमेव समकोणात् कर्णोपरि लम्बनोत्पादनद्वारा त्रिभुजक्षेत्रान्तर्गतस्य त्रिभुजद्वयस्य साजात्यात् अक्षक्षेत्राणि अनेकानि भवितुम् अर्हन्ति, किन्तु गोले मुख्यतया 8 अक्षक्षेत्राणि गृहीतानि सन्ति। यद्यपि सन्ति तानि बहूनि अक्षक्षेत्राणि गोलेऽस्मिन् प्रकटीभूतानि दृश्यन्ते च अस्माभिः, परञ्च मुख्यरूपेण येषां वैशिष्ट्यम् अस्माकं ग्रन्थे निबद्धं वर्तते, अस्माकं शास्त्रे च प्रतिपादितं वर्तते, तानि सन्ति 8 अक्षक्षेत्राणि। एवं च अक्षभानां फलभा तत्र प्रसिद्धा सा भुजा भवति, द्वादशाङ्कुलशङ्कुः तत्र कोटिः भवति, अक्षकर्णश्च कर्णः भवति। इदं समेषामपि अक्षक्षेत्राणां मूलं वर्तते। एवं मूलरूपे एतेषाम् एव प्रतिष्ठा अस्माकं शास्त्रेषु प्रतिपादिता वर्तते, शास्त्रकारैश्च अङ्गीकृतं वर्तते यत् इदमेव मूलं वर्तते, यस्य स्वरूपं यस्य च व्याख्यानं भवतां समक्षं मया उपस्थापितम्। इदानीं कीदृशं फलम् अक्षक्षेत्रज्ञानी न भवितुम् अर्हति विषयेऽस्मिन् आचार्यभास्करेण बहु सुष्ठुतया मन्ये तावत् श्लोकोऽयं निबद्धं यत् विद्या नाम नरस्य कर्तिलतुला भाग्यक्षये चाश्रयो धेनुः कामदुधारतिश्च विरहे नेत्रं तृतीयं च सा सत्कारायतनं कुलस्य महिमा रत्नैर्विना भूषणं तस्माद् अन्य उपेक्ष हेतु विषयं विद्याधिकारं कुरु। अर्थात विद्या येन प्रकारेण काम दुग्धा वर्तते, येन प्रकारेण सत्कारायतनं वर्तते, कुलस्य महिमा रत्नैर्विना न यथा प्रतीयते न च अस्माभिः प्राप्यते, एवं तृतीय नेत्रसदृशं यच्च वर्तते सा वर्तते विद्या। येन प्रकारेण विद्यया अस्माभिः यशः अर्थः कामस्य परिपूर्तिः वा प्राप्तुं शक्यते, प्राप्यते च, तथैव अक्षक्षेत्रज्ञानेन ये खलु दैवज्ञाः सन्ति तेषां प्रतिष्ठा भवति, तेषाम् उपलब्धिश्च भवति, वेदज्ञाने ते निपुणाः भवन्ति। एवं च गणितक्रियासु यत्र यत्र त्रैकोणमितिकसम्बन्धः प्रतिपादितः वर्तते तादृशानां समेषाम् अपि विषयाणाम् अवगमने सा मन्ये तावत् महत्त्वपूर्णं पदं प्राप्नुवन्ति। अनेन प्रकारेण अक्षक्षेत्रम् अवलम्ब्य बहु विस्तृतं वर्णनं
बहु विस्तृति च चर्चा अस्माकं शास्त्रे प्रतिपादिता वर्तते, येन यस्य ज्ञानम् आचार्यभास्करेण मन्ये तावत् सारल्येन संक्षिप्तेन च सर्वमिव उपस्थापितं वर्तते। इदमेव उक्त्वा तावत् विरम्यते। जयतु संस्कृतं, जयतु भारतम्।